यज्जः जनः पुनः
ऋतं च सत्यं चाभेद्धातपसोऽध्यजायत ततो रात्रजायत ततः समुद्रो अर्णवः समुद्रादर्णवादनि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशे सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत दिवं च पृथिवीं चान्तरिक्षमतो स्वः ॐ शन्नो देवीरविष्टयावो भवन्तु वेदये संयोरविस्रवन्तु नः ॐ प्राचीदिरग्निरधिपतिरसितो रक्षितादित्यानि सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितेभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दक्षिणादिन्द्रोऽधिपतिस्थिरस्थिराजे रक्षिता पितरैः सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दद्मः प्रतीचेदिक्वरुणोऽधिपतिः प्रीदाको रक्षितान्नमि सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितेभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दद्मः क्षोमोऽधिपतिः स्वयो रक्षिता शनिः सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दद्मः ध्रुवादिर्विष्णुरधिपतिः कल्मासग्रीवो रक्षिता मेरुरैः सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दद्मः ऊर्ध्वादिबृहस्पतिरधिपतिः सिद्रो रक्षिता वरसमि सवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमैस्तुभ्यो नमयेभ्यो अस्तु योऽस्मान्वष्टियं वयं दिस्मस्तं भोजं मे दद्मः पश्यन्त उत्तरम् देवं देवत्रा सूर्यमकन्म ज्योतिरुत्तमम् उदुत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणश्चाग्निः आप्राद्यामा पृथिवी अन्तरिक्षं सूर्यात्मा जगतस्तस्तुतस्य स्वाहा तचक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत
पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमनेन स्याम शरदः शतं भूयाश्च शरदः शतात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् हे ईश्वर दयानिधे भवत्कृपयानेन जपोपासनादिकर्मणा धर्मार्थकाममोक्षाणां सद्यः सिद्धिर्भविन्नः ॐ नमः संभवाय च मयभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अथ देवयज्ञ अथ संकल्पपाठ ॐ तत्सत् श्रीब्रह्मणा दिवसे द्वितीय प्रहरोत्तरार्धे वैवस्वते मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे एकवृन्दा षण्णवतिकोटि अष्टलक्ष त्रिपञ्चाशत्सहस्र षड्विंशत्युत्तरशततमे सृष्टिसंवत्सरे द्वाशीत्यधिक द्विसहस्रतमे वैक्रमाब्दे एकाधिक द्विशततमे श्रीमद्दयानन्दाब्दे उत्तरायणे वसन्तऋतौ फाल्गुनमासे शुक्लपक्षे नवम्यां तिथौ बुधवासरे रोहिणी नक्षत्रे प्रातःकाले शुभमुहूर्ते जम्बुद्वीपे भरतखण्डे आर्याभरतान्तर्गते उत्कलप्रान्ते तत्रस्थ नौकलमण्डले जुनानि ग्रामे तस्मिन् स्थिते गुरुकुल हरिपुरस्य पवित्र यज्ञशालायां सर्वविध कल्याणार्थम् अस्माभिरत्र
यदीयते अथाचम् ॐ अमृतोपस्तरणमसे स्वाहा ॐ अमृताभिधानमसे स्वाहा ॐ सत्ययसहस्रैर्मयस्रिहस्रयतां स्वाहा ॐ नास्तेऽस्तु ॐ न सर्वे प्राणास्तु ॐ अक्षार्मे चक्षुरस्तु ॐ कर्णयोर्मे स्तोत्रमस्तु ॐ बाहो ॐ उर्वार्मावोजस्तु ॐ अरिष्टानि लिङ्गानि तनुस्तन्वामे सहसन्तो अध्यस्वरस्तुति प्रार्थनोपासनाः ॐ विश्वानि देव सवितर्दुरितानि परासुवा यद्भद्रं तन्नासुवा हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुदेम कस्मै देवाय हविषा विधेम या आत्मजा वरदा यस्य विश्व उपासते प्रथितं यस्य देवः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वैकैत्राय जगतो बभूव य ईशस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम येन द्योरुग्रा पृथिवी च त्रिणा येन संस्तवितं येन नाकः योऽन्तरिक्षेण यतो विमानः कस्मै देवाय हविषा विधेम प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्ता मास्ते जुहमस्तन्नो अस्तु वयं स्यामपतयोरयिणाम् स नो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि विश्वा यत्र देवामृतमानसाना स्मृतिये धामन्नध्येरयन्ताम् अग्नेन यसुपधाराय अस्मान् विश्वानि देववयुनानि विद्वान् युयोधस्मज्जुहुराणमेनो भूयेष्ठान्तेन महुक्तिं विधेम इति स्वरस्तुति प्रार्थनोपासनाः अथ ज्ञानम् ॐ भूर्भुवः स्वः ॐ भूर्भुवः सर्गोरिवहुम्ना पृथिवी वरिम्ना
उत्तरस्मिन् विश्वे देवा यजमानश्च सीदता ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ समिधाग्निं गोस्तदाघ्रितर्बोधयतातिथे आस्मिन् हव्या जुहोतना सुसमित्ताय शोचिषर्भितं तीव्रं जुहोतना अग्नये जातवेदसे स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ तन्वासमिद्भिरङ्गिरोधृतेन वर्धयामसे बृहच्छोचायभिष्टा स्वाहा इदमग्नये गिरसे इदन्नमः ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयन्तैत्मात्मा जातवेदस्तेनेभ्यस्ववर्धस्वचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्धसे नानाद्येन समेधया स्वाहा इदमग्नये जातवेदसे इदन्नमः अतजलसिंह ॐ अदितेऽनुमन्यस्व ॐ अनुमतेऽनुमन्यस्व ॐ सरस्वत्यानुमन्यस्व ॐ देवसवितः प्रसवयजं प्रसवयजपतिं भगाय दिव्यो गन्धर्वः केतपः केतं नः पुनातु वाचस्पतिर्वाचं नः स्वदतो ॐ अग्नये स्वाहा इदमग्नये इदन्नमः
प्रजापते स्वाहा इदं प्रजापते नमः ॐ इंद्राय स्वाहा